फर्स्ट हरि ओं मा ओं सत्यश्रृंगिका विश्वेदेहा युग्मरूपा नान्दीमुखा भूर्भुवः स्वः इदं वः पाद्यं पादावने जनं पादवक्षालनं वृद्धिः ओं सवोत्ताः मातृपितामही प्रपितामही ओं नान्दीमुख्या भूर्भुवः स्वः इदं वः पाद्यं पादावने जनं पादवक्षालनं वृद्धिः ओं स्वगोत्राः पितृ पितामह प्रमितामह नान्दी मुखाः ओम भूर्भुवः स्वः इदं वः पाद्यं पादावने प्रक्षालनं वृद्धिः द्वितीयगोत्राः मातामह प्रमातामह वृद्ध प्रमातामह सपत्निकाः नान्दी मुखाः भूर्भुवः स्वः इदं वः पाद्यं पादावने जनं पाद प्रक्षालनं वृद्धिः आसन आसन है हरि ओं मा ओं सत्यवसुमङ्गिकाः विश्वेदेवाः युग्मरूपाः नान्दीमुखाः भूर्भुवः स्वः इदमासनं सुखासनं भो नमो नमः नान्दी श्राद्धौ क्षणौ क्रियेतां यथा प्राप्नुवाव ओं स्वगोत्राः मातृ पितामही प्रपितामहय नान्दीमुख्य भूर्भुवः स्वः इदम् आसनं सुखासनं भो नमो नमः नान्दी श्राद्धे क्षणौ क्रियेतां यथा प्राप्नुवन्तो भवन्तः तथा प्राप्नुवाव ॐ स्वगोत्राः पितृ पितामह वृद्ध प्रपितामहाः नान्दीमुखाः भूर्भुवः स्वः इदमासनं सुखासनं भो नमो नमः नान्दी श्राद्धे क्षणौ क्रियेतां यथा प्राप्नुवन्तो भवन्तः तथा प्राप्नुवाव मातामह प्रमातामह वृद्ध प्रमातामहाः सपत्निकाः नान्दीमुखाः ओं भूर्भुवः स्वः इदमासनं सुखासनं भो नमो नमः नान्दी श्राद्धौ क्षणौ क्रियेतां यथा प्राप्नुवन्तो भवन्तः तथा प्राप्नुवाव ससी सुवाससी इमे वाससी सुवाससी इमे यज्ञे यज्ञोपवीते सुयज्ञोपवीते गंध ओम अयम वो गंधः सुगंधः इमे अक्षताः स्वक्षताः ओम इमानि पुष्पाणि सुपुष्पाणि अयं वो धूपः सुधूपः अयं वो दीपः सुदीपः सुताम्बूलम् इदं पूगीफलं सुपूगीफलम् एष दक्षिणा सुदक्षिणाः इसके बाद दुर्वा को लो हर बार जो है दुर्वा और अक्षत ये यजमान के हाथ पे देना है ये अपने पास रखो तुम्हें ही जल्दी रखना है शुरू करें जो हरि ओम ओम सत्यवसुसंज्ञकाः विश्वेदेवाः युग्मरूपाः नान्दीमुखाः ओम भूर्भुवः स्वः
इदं गंधाद्यरचनं स्वाहा संपद्यतां वृद्धिः। ओम स्वगोत्राः मात्रो पितामही प्रपितामह्यो नन्दी मुख्यः। ओम भूर्भुवः स्वः इदं गंधाद्यरचनं स्वाहा संपद्यतां वृद्धिः। ओम स्वगोत्राः पिता पित्रो पितामह वृद्ध प्रपितामहः नान्दी मुखाः। भूर्भुवः स्वः इदं गंधाद्यरचनं स्वाहा संपद्यतां वृद्धिः। द्वितीय गोत्राः मातामह प्रमातामह वृद्ध प्रमातामहः सपत्निकाः नान्दी मुखाः। ओम भूर्भुवः स्वः इदं गंधाद्यरचनं स्वाहा संपद्यतां वृद्धिः। हरिः ओम। ओम सत्यवसु संज्ञकाः विश्वे देवाः युग्मरूपाः नान्दी मुखाः। भूर्भुवः स्वः इदं युग्म ब्रह्मण भूजन पर्यन्त आमान निष्क्रिय भूतं दिव्यं मृग स्वरूपेण स्वाहा संपद्यतां वृद्धिः। ओम स्वगोत्राः मात्रो पितामही प्रपितामह्य नान्दी मुख्यः। भूर्भुवः स्वः इदं युग्म ब्रह्मण भोजन पर्याप्तम् आमान निष्क्रिय भूत द्रव्य अमृत स्वरूपेण स्वाहा संपद्यतां वृद्धिः। ओम स्वगोत्राः पितृ पितामह वृद्ध प्रपितामहाः नान्दी मुखाः। ओम भूर्भुवः स्वः इदं युग्म ब्रह्मण भोजन पर्याप्तम् आमान्न निष्क्रिय भूतं द्रव्यमृत स्वरूपेण स्वाहा संपद्यतां वृद्धिः। ओम द्वितीय गोत्राः मातामह प्रमातामह वृद्ध प्रमातामहाः सपत्निकाः नान्दी मुखाः। भूर्भुवः स्वः इदं युग्म ब्रह्मण भोजन पर्यन्तम् आमान्न निष्क्रिय द्रव्य भूतं द्रव्य अमृत रूपेण स्वाहा संपद्यतां वृद्धिः। हरिः ओम। ओम सत्यवसु संज्ञकाः विश्वे देवाः युग्मरूपाः नान्दी मुखाः। प्रियन्ताम् ओम स्वगोत्राः मातृ पितामह स्वगोत्राः मातृ पितामहे प्रपितामहः नान्दी मुख्यः। प्रियन्ताम् द्रोण मध्ये जल सोडा एक पडी त्यानंतर इथे सोडा। हरिः ओम स्वगोत्राः पित्रो पितामह वृद्ध प्रपितामहः नान्दी मुखाः। प्रियन्ताम् द्वितीय गोत्राः मातामह प्रमातामह वृद्ध प्रमातामहः सपत्निकाः नान्दी मुखाः। प्रियन्ताम् हरि ओम शिवा आपः सन्तु अक्षतं चारिष्टं चास्तु। ओम सौमनस्यमस्तु। अघोराः पितरः सन्तु। हाथ जोड़ो बसे सब सत्या आशीषः। यजमान धन कनक संपदस्तु। द्राक्ष मूल मतलब अदरक ठीक है न।
यव दक्षिणा हादिव अर्णम मूलं जव दक्षिणा दुर्वा नहीं सहज मी म्हटलं नंतर प्रसाद असं काही आता नको आहे हां ठीक आहे दुर्वा जल सब में ही रहेगा ठीक मान हां सब में ही रहेगा सत्य जो की एक परिवार ना हरि ओम मा सत्यवश संज्ञकाः विश्वे देवाः युग्मरूपाः नांदी मुखाः भूर्भुवः स्वः कृतस्य नांदी श्राद्धस्य फल प्रतिष्ठा सिद्धार्थं द्राक्षामलक यव मूल निष्क्रियणीयं दक्षिणां दातुमहं उत्सृज्ये स्वगोत्राः मात्रो पितामही प्रपितामहीयः नान्दी मुख्यः ओं भूर्भुवः स्वः कृतस्य नान्दी श्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं द्राक्षामलक यवमूल निष्क्रियणीं दक्षिणां दातुमहम् उत्सृजे स्वगोत्राः पितरो पितामह वृद्ध प्रपितामहः नान्दी मुखाः ओं भूर्भुवः स्वः कृतस्य नान्दी श्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं द्राक्षा यव मूल निष्क्रियणीं दक्षिणां दातुमहमुत्सृज्ये ओं द्वितीय गोत्राः मातामह प्रमातामह वृद्ध प्रमातामहाः सपत्निकाः नान्दी मुखाः ओं भूर्भुवः स्वः कृतस्य नान्दी श्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं द्राक्षामलक यव मूल निष्क्रियणीं दक्षिणां दातुमहमुत्सृज्ये ओम उपास्मै गायता नरः पवमाना येन्दवे अभिदेवा श्राद्धं सम्पन्नं सुसम्पन्नं अस्तु परिपूर्णः पूर्णः अनेन सांकल्पिक विधिना कृतेन नान्दी श्राद्धेन नान्दी मुखाः पितरं प्रियन्तान् नाम नमः इति आपला नान्दी श्राद्ध पूर्ण झाले